नमस्कार मित्राणि शुभसन्ध्या। OSSTT 20-21 ये विद्यार्थिनः सन्ति तेषां कृते सत्रमिदम् अत्यन्तं महत्त्वपूर्णं वर्तते। यतोहि सत्रेऽस्मिन् अस्माकं चर्चायाः विषयः अस्ति संस्कृतसाहित्यक्षेत्रे कवीनां लेखकानां च योगदानं सन्दर्भे। तर्हि प्रारम्भः गतसत्रे अपि वयं तथैव परीक्षोपयोगिनः 20 प्रश्नान् समाधृत्य चर्चां कृतवन्तः। तथैव अद्यापि वयम् अभ्याससत्रे तथैव इतोपि 20 प्रश्नान् स्वीकृत्य चर्चां कुर्मः। ये खलु परीक्षोपयोगिनः प्रश्नाः सन्ति। तर्हि प्रारम्भं कुर्मः एव। पश्यामः प्रथमः प्रश्नः कः अस्ति। प्रथमः प्रश्नः अस्ति उरुभङ्गः रचितं केन उरुभङ्गं रचितं। विकल्पाः सन्ति, चत्वारः विकल्पाः। कालिदासेन, भवभूतिना, भाषेण, बाणभट्टेन। किञ्चित् एकवारम् एतेषु विषयेषु स्पष्टतां करोमि। कालिदासस्य सप्तकृतयः सन्ति एव। ते च भवन्ति महाकाव्यद्वयं, खण्डकाव्यद्वयं, नाटकत्रयम्। इत्युक्ते कालिदासस्य सप्तकृतयः सन्ति। महाकाव्यद्वयम् इत्युक्ते भवति कुमारसम्भवं, पुनश्च रघुवंशं, पुनश्च खण्डकाव्यं द्वयं ऋतुसंहारः, पुनश्च मेघदूतम्। इदानीं पश्यन्तु, नाटकत्रयम् अभिज्ञानशाकुन्तलं, विक्रम उर्वशीयं, मालविक अग्निमित्रम्। अतः अत्र उरुभङ्गः न आगच्छति। अतः कालिदासः इत्यस्य रचयिता न भवति। प्रथमविकल्पः न भवति एव। परवर्तिसमये अस्ति भवभूतिना। भवभूतेः अपि कृतीनां विषये इदानीं जानीमः। भवभूतेः कृतिः भवति उत्तररामचरितं, मालती, मालतीमाधवम्। एतत् सर्वं भवति माधवीयचरितं भवभूतिना। अतः उरुभङ्ग अपि भवभूतिना अपि कृतिः नास्ति। इदानीं पश्यन्तु, भासस्य 13 कृतयः सन्ति। तेषु 13 कृतिषु एव उरुभङ्गः आगच्छति। यतो बाणभट्टस्य कादम्बरी प्रसिद्धा अस्ति, अर्थात् बाणभट्टः अपि न भवति। अतः सम्यक् उत्तरम् अत्र भवति भासेन। भासस्य 13 कृतयः सन्ति। एकवारं सामान्यरूपेण संक्षेपेण एव श्रावयामि। नाटकद्वयमेव रामायणसन्दर्भात् अभिषेकनाटकं, प्रतिमानाटकं। महाभारतसन्दर्भात् एव महाभारतसन्दर्भात् नाटकानि अपि सन्ति। यथा उरुभङ्गः अस्ति, दूतकाव्यमस्ति, कर्णभारः, दूतघटोत्कचः, पञ्चरात्रं, मध्यमव्यायोगः, बालचरितम्। अतः महाभारतसन्दर्भात् एव उरुभङ्गनाटकम् आगच्छति। अतः एतस्य रचयिता भवति भासः, महाकविः। अस्ति पदेन आरब्धं काव्यं किम्। अस्ति इति पदं समादृत्य कः पद्यम् आरब्धं भवति। विकल्पाः सन्ति ऋतुसंहारः, नैषधीयचरितं, रघुवंशः, कुमारसम्भवः। पश्यन्तु, अत्र कालिदासस्य कृतित्रयम् अत्र अस्ति। ऋतुसंहारः, रघुवंशः, कुमारसम्भवम्। एतत् नैषधीयचरितं कस्य कृतिः अस्ति। श्रीहर्षस्य कृतिः भवति नैषधीयचरितम्। अत्र प्रश्नः अस्ति, अस्ति इति पदेन आरब्धं काव्यं किम् इति। अस्ति इति पदेन आरब्धं काव्यं किम्। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति अपि। अस्ति इति पदेन आरब्धं काव्यं भवति कुमारसम्भवं। कालिदासस्य कृतिः अस्ति, महाकाव्यम् अस्ति कुमारसम्भवम्। अस्ति उत्तरास्यां दिशि पर्वतराजो नाम न अस्ति उत्तरास्यां दिशि देवतात्मा हिमालयो नाम नगाधिराज। कुमारसम्भवस्य प्रथमं वाक्यम् एव भवति। परवर्ती प्रश्नं प्रति गच्छामः। मालतीमाधवं केन विरचितं। मालतीमाधवम् एतत् किम् अस्ति इति प्रश्नः अस्ति। क्षम्यतां, मालतीमाधवम् एकं किम् अस्ति। नाटकं, व्यायोगः, भाणः, प्रकरणं। सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति मालतीमाधवम् एकं किं भवति। यदि सम्यक् उत्तरं वयम् अत्र चर्चां कुर्मः, मालतीमाधवम् एकं भवति प्रकरणम्। अत्र 10 प्रकरणाः सन्ति एव। बहुजनाः एतत् नाटकम् इति वदन्ति, किन्तु मालतीमाधवं भवति एकं प्रकरणं भवति। अत्र कदाचित् प्रश्नः भवितुम् अर्हति, मालतीमाधवम् एतस्य रचयिता कः। एतत् मालतीमाधवं भवति भवभूतिना कृतिः वर्तते। भवभूति इतोपि कृतयः सन्ति, यथा उत्तररामचरितं। प्रश्नः आसीत् मालतीमाधवम् एकं किं। मालतीमाधवम् एकं प्रकरणं भवति। अत्र 10 प्रकरणाः सन्ति। मालतीमाधवस्य रचयिता भवति भवभूति। भवभूतेः इतोपि एका कृतिः अस्ति उत्तररामचरितं। परवर्ती प्रश्नं प्रति गच्छामः। दण्डीनः किम् इति प्रश्नः अस्ति। दण्डिन उपमा अथवा अर्थगौरवं, श्लेषमयप्रबन्ध, पदलालित्यं। वाक्यमेकम् अस्ति, तदेव श्रावयामि। उपमा कालिदासस्य भारवे अर्थगौरवम्। दण्डीनः पदलालित्यं माघे सन्ति त्रयो गुणाः। अतः दण्डीनः प्रसिद्धं किमस्ति, पदलालित्यम् अस्ति।
महर्षि दण्डे कृतित्रयमेव प्रसिद्धम् अस्ति तत् एकवारं श्रावयामि। दण्डिनः कृतित्रयम् एकमस्ति दशकुमारचरितं, पुनश्च अस्ति काव्यादर्श, पुनश्च अवन्तिसुन्दरी कथा। एवं प्रकारेण दण्डिनः कृतित्रयं प्रसिद्धं वर्तते एव। परवर्ती प्रश्नं पश्यन्तु। कादम्बरीयका का अस्ति इति प्रश्नः अस्ति। कादम्बरीयका का? कथा, आख्यायिका, चम्पू, काव्यं। समीचीनम् उत्तरं ये जानन्ति ते वक्तुम् अर्हन्ति अपि। कादम्बरीयका का? कादम्बरीयका कथा भवति। सर्वे स्थापयन्तु स्मरणे, कादम्बरीयका कथा भवति। कादम्बरी इत्यस्य रचनाकारः कः भवति? कादम्बरी इत्यस्य रचनाकारः भवति बाणभट्टः एव। कादम्बरी रचनाकारः भवति बाणभट्टः। परवर्ती प्रश्नं पश्यन्तु। शृङ्गारशतकस्य प्रणेता कः इति प्रश्नः अस्ति। शृङ्गारशतकं जानीमः। शृङ्गारशतकस्य प्रणेता कः? श्रीहर्षः, भर्तृहरिः, जयदेवः, त्रिविक्रमभट्टः। सामान्यरूपेण पश्यन्तु। त्रिविक्रमभट्टस्य प्रसिद्धं किम् अस्ति? नलचम्पू। जयदेवस्य गीतगोविन्द। अतः भर्तृहरेः एव शतकत्रयं प्रसिद्धम् अस्ति। एकमस्ति शृङ्गारशतकं, नीतिशतकं, पुनश्च वैराग्यशतकम्। अत्र शतकम् एव सुभाषितानि उपलब्धानि सन्ति, अतः अत्र शतकत्रयम् इति अपि प्रसिद्धं भवति। अतः शृङ्गारशतकस्य प्रणेता भर्तृहरिः एव भवति एव। भर्तृहरेः प्रसिद्ध कृतित्रयं नीतिशतकं, वैराग्यशतकं, शृङ्गारशतकम्। इदानीं परवर्ती प्रश्नं प्रति गच्छामः। जयदेवस्य गीतगोविन्दे सर्गाः सन्ति। वयं जानीमः एव जयदेवमेव। जयदेवस्य गीतागोविन्दे कति सर्गाः सन्ति? उत्कलीयः कविः भवति एव जयदेवः। तस्य पत्नी भवति पद्मावती। अतः प्रश्नः अस्ति अत्र जयदेवस्य गीतागोविन्द अर्थात् तत्र कति सर्गाः सन्ति? समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। जयदेवस्य गीतगोविन्दे सर्गाणां संख्या भवति 12 एव। जयदेवः स्वस्य गीतगोविन्दे 12 सर्गाः एव लिखितवान् एव। प्रश्न बहुरूपेण भवितुम् अर्हति। गीतगोविन्दस्य रचनाकारः कः, अथवा जयदेवस्य पत्नी का, पद्मावत्याः पतिः कः। एवं प्रकारेण भिन्नभिन्नरूपेण अपि प्रश्नः भवितुम् अर्हति। अतः तदनुगुणं वयं किञ्चित् सिद्धतां कुर्मः। अत्र विषयत्रयं स्मरणे स्थापनीयं। जयदेवस्य पत्नेः नाम किं? पद्मावती। जयदेवस्य कृतिका गीतगोविन्द इति। परवर्ती प्रश्नं प्रति गच्छामः। त्रिविक्रमभट्टस्य कृतिः। त्रिविक्रमभट्टस्य कः कृतिः अस्ति? नलचम्पू, भारतचम्पू, यशस्तिलकचम्पू, चम्पूरामायणम्। एतेषु त्रिविक्रमभट्टस्य कृतिः का अस्ति इति प्रश्नः अस्ति एव। यदि सम्यक् उत्तरं यदि वयं चर्चयामः, अत्र सम्यक् उत्तरं भवति नलचम्पू एव। त्रिविक्रमभट्टस्य कृतिः अत्र भवति नलचम्पूः। नलचम्पूः इत्यस्य रचनाकारः त्रिविक्रमभट्टः एव। परवर्ती प्रश्नं प्रति गच्छामः। श्रीहर्षस्य काव्यस्य नायिका दमयन्ती कन्या भवति। विदर्भस्य, निषधस्य, कौशलस्य अङ्गस्य। समीचीनम् उत्तरं ये जानन्ति ते वक्तुम् अर्हन्ति एव। श्रीहर्षस्य काव्यस्य नायिका दमयन्ती कन्या भवति। कस्य कन्या भवति? सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। श्रीहर्षस्य रचनाविषये प्रारम्भिकसमये पश्यन्तु। श्रीहर्षः किं रचितवान्? नैषधीयचरितं रचितवान्। नैषधीयचरितं कस्मात् उद्धृतः अस्ति इत्युक्ते महाभारतात् उद्धृतः अस्ति। अत्र नलदमयन्ती विषये एव वर्णितः एव अस्ति। अतः अत्र दमयन्ती तस्य कन्या नाम दमयन्ती कन्या नाम भवति। नायकः तत्र नल भवति, नायिका दमयन्ती भवति। अत्र दमयन्ती कस्य राज्यस्य कन्या भवति इति प्रश्नः अस्ति। यदि सम्यक् उत्तरं वयं चर्चां कुर्मः, दमयन्ती कन्या भवति विदर्भराज्यस्य। विदर्भराज्यस्य एव कन्या अस्ति दमयन्ती। किञ्चित् यदा कदा वयं पठामः प्रत्येकस्य अंशं स्पर्शं कृत्वा गच्छामः, येन अधिकः लाभः भविष्यति। श्रीयस्य काव्यस्य नायिका दमयन्ती विदर्भराज्यस्य कन्या भवति। परवर्ती प्रश्नः अस्ति। दण्डीनः प्रबन्धाः सन्ति। दण्डीसन्दर्भे प्रश्नः अस्ति। सामान्यरूपेण चर्चां कुर्मः। दण्डिनः प्रबन्धसङ्ख्या यदि चर्चां कुर्मः तर्हि 3 प्रबन्धाः एव सन्ति। प्रारम्भिकसमये अस्ति दण्डिनः प्रमुखम् अस्ति, यस्य नाम भवति दशकुमारचरितं। परवर्तीकाले अस्ति तस्य द्वितीयः भवति काव्यादर्शः। तृतीयः अस्ति अवन्तिसुन्दरी कथा इति। एवं प्रकारेण तस्य प्रबन्धत्रयमेव सुप्रसिद्धं वर्तते एव। दण्डीनः विषये इतोपि एकं वाक्यं प्रसिद्धम् अस्ति। दण्डीनः पदलालित्यम्। उपमा कालिदासस्य भारवे अर्थगौरवं
दण्डीनः पदलालित्य माघे सन्ति त्रयो गुणाः। प्रतिवर्षम् एतस्मात् श्लोकात् प्रश्नम् एकं निश्चयेन भवति, अतः भवन्तः सर्वे एतत् किञ्चित् स्मरणे स्थापयन्तु। दण्डीनः प्रबन्धसङ्ख्या भवति त्रयः एव। परवर्ती प्रश्नं प्रति गच्छामः। हर्षचरितम् इका का अस्ति? कथा अथवा चम्पू अथवा आख्यायिका अथवा नाटकं? समीचीनम् उत्तरं ये जानन्ति ते वक्तुम् अर्हन्ति एव। हर्षचरितम् एतदेकं किमस्ति? ततः पूर्वं किञ्चित् जानन्तु। हर्षचरितस्य रचनाकारः कः अस्ति? हर्षचरितस्य रचनाकारः भवति बाणभट्टः एव। हर्षस्य जीवनचरितविशेषस्य वर्णनं करोति। हर्ष इत्युक्ते श्रीहर्षः। श्रीहर्षस्य जीवनं सम्पूर्णं सः अत्र वर्णनं करोति, अतः हर्षचरितम् इति अत्र लिखितम् अस्ति। बाणभट्टस्य कृतिद्वयम् एकमस्ति हर्षचरितम्, अन्यम् एकमस्ति कादम्बरी। तस्य कृतिद्वयमेव प्रसिद्धम् अस्ति, इदानीमपि उपलब्धः अपि अस्ति समाजे। अत्र प्रश्नः अस्ति हर्षचरितम् एकं किम् अस्ति? कथा, चम्पू, आख्यायिका, नाटकं। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। हर्षचरितम् एकं किम् अस्ति? अत्र समीचीनम् उत्तरम् एतत् भवति। परवर्ती प्रश्नं प्रति गच्छामः। गीतगोविन्दस्य प्रणेता कः? प्रश्नं भवन्तः द्रष्टुम् अर्हन्ति। 12 प्रश्नः अस्ति। गीतगोविन्दस्य प्रणेता कः? रूपगोस्वामी, जीवगोस्वामी, जयदेवः, विश्वनाथः इति। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। गीतगोविन्दस्य रचनाकारः अथवा प्रणेता कः? समीचीनम् उत्तरम् अत्र भवति जयदेवः एव। जयदेव गीतगोविन्दस्य रचनां करोति। सामान्यरूपेण पुनरेकवारं गीतगोविन्दस्य विषये वदामि। गीतगोविन्दस्य रचनाकारः जयदेवः। तत्र 12 सर्गाः सन्ति, द्वितीयबिन्दुः अस्ति। गीतगोविन्दस्य रचनाकारः जयदेवः उत्कलीयः कविः। पुनश्च तस्य पत्न्याः नाम भवति पद्मावती इति। अतः एतद् भवति जयदेवस्य सामान्यजीवनवृत्तान्तं। विश्वनाथः जानीमः वयमेव, साहित्यदर्पणस्य रचनाकारः विश्वनाथः एव। परवर्ती प्रश्नं प्रति गच्छामः। परवर्ती प्रश्नः अस्ति नळचम्पूः कृतिः अस्ति। नळचम्पू इत्यस्य रचनाकारः कः इति प्रश्नं करोति एव। खेमेन्द्रस्य, भोजदेवस्य, त्रिविक्रमभट्टस्य, बाणभट्टस्य। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। नळचम्पू इत्यस्य रचनाकारः कः इति अत्र समीचीनम् उत्तरं भवति। नळचम्पू इत्यस्य रचनाकारः भवति त्रिविक्रमभट्टः एव। इदानीं किञ्चित् खेमेन्द्रस्य का कृतिः अस्ति एकवारं जानीमः। खेमेन्द्रस्य कृतिः भवति बृहत्कथामञ्जरी इति। बृहत्कथामञ्जरी एव तस्य खेमेन्द्रस्य एव कृतिः भवति। तथैव भोजदेवस्य कृतिः भवति चम्पूरामायणं, सरस्वतीकण्ठाभरणम्। एतत् सर्वं भवति भोजदेवस्य एव कृतिः। पुनश्च बाणभट्टस्य विषये तु उक्तवान् एव पूर्वमेव। बाणभट्टस्य कृतिद्वयं प्रसिद्धम् अस्ति। एकमस्ति हर्षचरितं, द्वितीयमस्ति कादम्बरी एव। अतः सामान्यरूपेण वयं ज्ञातवन्तः सर्वेषां विषये। नळचम्पू कृतिः कस्य अस्ति इत्युक्ते त्रिविक्रमभट्टस्य। त्रिविक्रमभट्टः एव नळचम्पू इत्यस्य रचनां करोति। नळचम्पू विषये अत्र नळ दमयन्ती विषये वर्णनम् अस्ति। अत्र एतद् भवति प्रथमं चम्पूकाव्यम् इति वक्तुं शक्नुमः एव अपि। परवर्ती प्रश्नं प्रति गच्छामः। नैषधकाव्यस्य कथावस्तुनः आधारितग्रन्थः। जानीमः वयं नैषधीयचरितं। नैषधकाव्यस्य कथावस्तुनः आधारितग्रन्थः कः अस्ति? रामायणं, महाभारतं, विष्णुपुराणं, भागवतं। नैषधीयकथावस्तु कस्मात् ग्रन्थात् गृहीतः अस्ति? रामायणात् भवति। एषः प्रश्नसङ्ख्या 14 अस्ति। क्षम्यताम्, अत्र 14 प्रश्नसङ्ख्या अस्ति। 11 इति अभवत् 11। नैषधकाव्यस्य कथावस्तुनः आधारितग्रन्थः भवति, अर्थात् नैषधकथां कस्मात् ग्रन्थात् उद्धृतः अस्ति इति प्रश्नः अस्ति। अत्र समीचीनम् उत्तरं भवति महाभारतात्। महाभारतात् एव अयं प्रश्नः, अयं विषयः गृहीतः अस्ति। महाभारते एव तत्र नळदमयन्ती विषये सम्पूर्णविवरणम् अस्ति। तद् आधारीकृत्य एव श्रीहर्षः नैषधीयकाव्यस्य एव रचनां करोति। रामायणं, विष्णुपुराणं, भागवतम् एतस्मात् नास्ति। सम्यक् उत्तरं भवति महाभारतात्। नैषधीयकाव्य महाभारतात् एव उद्धृतः अस्ति। परवर्ती प्रश्नं प्रति गच्छामः। नैषधकाव्यस्य रचनाकारः भवति श्रीहर्षः। श्रीहर्षस्य सभापण्डितः आसीत् बाणभट्टः। बाणभट्टः अपि रचनाद्वयम् अस्ति, हर्षचरितं, कादम्बरी इति। परवर्ती प्रश्नं प्रति गच्छामः। 15 प्रश्नः अस्ति। मालतीमाधवं कृतिः अस्ति। एतेषु कः मालतीमाधव इत्यस्य रचनाकारः भवति?
कालिदासः भासः भवभूति श्रीहर्षः। यदि समीचीनम् उत्तरम् अत्र पश्यामः तर्हि अत्र समीचीनम् उत्तरं भवति भवभूति इति। यतो हि कालिदासस्य सप्तकृतयः सन्ति, खण्डकाव्यद्वयं, महाकाव्यं द्वयं, नाटकत्रयं। खण्डकाव्यं द्वयं किं किम् इत्युक्ते प्रारम्भिकसमये ऋतुसंहारं मेघदूतं, महाकाव्यं द्वयं कालिदासस्य भवति रघुवंशं कुमारसम्भवं, नाटकत्रयम् अभिज्ञानशाकुन्तलं, मालविकाग्निमित्रं, विक्रमोर्वशीयम्। अतः कालिदासः न भवति एव। भासस्य तथैव 13 नाटकानि प्रसिद्धानि सन्ति। अभिषेकनाटक, प्रतिमानाटक, पुनश्च अग्रे अस्ति इतोपि अस्माकं महाभारतसन्दर्भात् अस्ति उरुभङ्गः, दूतकाव्यं, कर्णभारः, दूतघटोत्कचः, पञ्चरात्रं, मध्यमव्यायोगः, बालचरितम्। एवं प्रकारेण अत्र सप्त गच्छन्ति। पुनश्च अस्ति योगन्धनारायणसन्दर्भात्, उदयनसन्दर्भात् योगन्ध प्रतिज्ञयोगन्धनारायणः प्रथमे अस्ति, द्वितीये अस्ति प्रतिज्ञयोगन्धनारायणात् परं भवति स्वप्नवासवदत्तं, प्रसिद्धं नाटकमस्ति भासस्य। पुनश्च कथासन्दर्भात् अस्ति कथाद्वयं प्रसिद्धम् अस्ति। अतः भासस्यपि न भवति, श्रीहर्षस्य उक्तमेव पूर्वमेव, श्रीहर्षस्य कृतिः भवति नैषधीयचरितम्। अतः सम्यक् उत्तरम् अत्र भवति भवभूति एव। परवर्ती प्रश्नं प्रति गच्छामः। भासस्य कृतीनां संख्या 10, 11, 12, 13। समीचीनम् उत्तरं ये जानन्ति वक्तुमर्हन्ति भासस्य कृतीनां संख्या का अस्ति इति। समीचीनं सम्यक् उत्तरं भवति भासस्य कृतीनां संख्या भवति 13 एव। 13 भासस्य कृतयः एव सन्ति एव। इत्युक्ते प्रारम्भिकसमये अस्ति भासस्य नाटकद्वयम् अर्थात् रामायणसन्दर्भात्, तदनु महाभारतसन्दर्भात् सप्तनाटकानि, पुनश्च उदयनसन्दर्भात् नाटकद्वयं, कथासन्दर्भात् द्वयम्। एवं प्रकारेण भासस्य 13 कृतयः एव प्रसिद्धाः सन्ति। परवर्ती प्रश्नं प्रति गच्छामः। कालिदासस्य महाकाव्यसंख्या, कालिदासः कति महाकाव्यानां रचनां कृतवान् इति प्रश्नः अस्ति। सम्यक् उत्तरम् अत्र भवति संख्या द्वयमेव। कालिदासस्य महाकाव्यसंख्या द्वयं भवति। एकमस्ति कुमारसम्भवं, द्वितीयः अस्ति रघुवंशं। कुमारसम्भवे भवन्तः ज्ञातुं पारयन्ति कुमारस्य जन्म अर्थात् कार्तिकेयस्य जन्म, पुनश्च हिमालये पार्वत्याः तपस्या इत्यादि विषये वर्णितः अस्ति कुमारसम्भवे। तथैव द्वितीय रघुवंशे सम्पूर्ण रघुवंशस्य एव वर्णनम् अत्र अस्ति, प्रथमराजातः अन्तिमराजापर्यन्तम्। अत्र रघुः सर्वश्रेष्ठ महान् राजा आसीत् इति अत्र दर्शयति एव। रघु कथं पुत्रप्राप्तिः करोति इत्यादि विषये अपि तत्र वर्णितः अस्ति एव। अतः कालिदासस्य महाकाव्यसंख्या विषये भवति चेत् कालिदासस्य महाकाव्यानां संख्या भवति द्वयमेव। खण्डकाव्ये यदि अत्र पृच्छति तर्हि खण्डकाव्यमपि द्वयमस्ति। एकमस्ति मेघदूतम्, अपरम् एकमस्ति ऋतुसंहारः इति। नाटकानां विषये संख्या पृच्छति चेत् नाटकसंख्या भवति 3। अभिज्ञानशाकुन्तलं, मालविकाग्निमित्रं, पुनश्च विक्रमोर्वशीयम्। इदानीं परवर्ती प्रश्नं प्रति गच्छामः। बाणभट्टस्य कादम्बरी एका का अस्ति? कथा, चम्पू, बिरुदम्, आख्यायिका। समीचीनम् उत्तरं ये जानन्ति वक्तुमर्हन्ति एव। एतद् कादम्बरी एका का अस्ति इति। समीचीनम् उत्तरम् अत्र भवति बाणभट्टस्य कादम्बरी एका अस्ति, कथा एव। बाणभट्टस्य कृतिद्वयं प्रसिद्धमस्ति। सः हर्षवर्धनस्य एव सभापण्डितः आसीत्। तत्र हर्षस्य चरितं समाधृत्य एव हर्षचरितम् इति एकं पुस्तकं लिखति, पुनश्च कादम्बरी इति एकम् अपि कथामपि लिखति। अतः हर्षस्य कृतिद्वयमेव प्रसिद्धमस्ति। क्षम्यतां, हर्षस्य तु एकमेव, बाणभट्टस्य कृतिद्वयम्, एकमस्ति कादम्बरी, पुनश्च हर्षचरितमेव। परवर्ती प्रश्नं प्रति गच्छामः। वैराग्यशतकस्य कविः कः? जानीमः एव वैराग्यशतकं। वैराग्यशतकस्य कविः कः अस्ति इति प्रश्नः अस्ति। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। 4 विकल्पाः सन्ति। भवभूतिः, भर्तृहरिः, श्रीहर्षः, माघः इति। समीचीनम् उत्तरं यदि पश्यामः चेत् तत्र समीचीनम् उत्तरं भवति भर्तृहरिः एव। महर्षि भर्तृहरिः एव वैराग्यशतकस्य रचनाकारः अस्ति। अत्र वैराग्ये कथं प्राप्तिः भवेत् एव तस्मिन् विषये अधिकाधिकम् उल्लिखितः अस्ति। भर्तृहरेः कृतित्रयम् अस्ति एव। एकमस्ति वैराग्यशतकं, पुनश्च शृङ्गारशतकम्, इतोपि नीतिशतकम्। अत्र 100 श्लोकाः सन्ति। अतः तदा तत् समाधृत्य एव एतस्य नाम भवति शतकम् इति। वैराग्यशतके 100 श्लोकशतकं, नीतिशतके अपि 100 श्लोकाः सन्ति। तथैव शृङ्गारशतके अपि 100 श्लोकाः सन्ति एव। अतः कृतिः भवति वैराग्यशतकस्य भर्तृहरिः। भवभूतिः कृतिः भवति
उत्तररामचरितं मालतिमाधवमेव। श्रीहर्षस्य कृतिः अस्ति नैषधीयचरितम्। इदानीम् अन्तिमं प्रश्नं पश्यन्तु। 20तमः प्रश्नः अस्ति, शकुन्तलायाः जननी अस्ति उर्वशी, रम्भा, मेनका, चित्राङ्गदा एव। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। शकुन्तला कस्याः जननी भवति? क्षम्यतां, शकुन्तलायाः जननी। शकुन्तला कस्य जननी इति प्रश्नः नास्ति, क्षम्यतां। शकुन्तलायाः मातुः नाम किम् इति प्रश्नः अस्ति। उर्वशी, रम्भा, मेनका, चित्रभङ्गा। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र समीचीनम् उत्तरमस्ति मेनका इति। अप्सरा अस्ति, तस्याः कन्या भवति एव शकुन्तला। अभिज्ञानशाकुन्तलात् एव शकुन्तला इति नायिकायाः नाम आगच्छति एव। शकुन्तलायाः माता शकुन्तला, अभिज्ञानशाकुन्तला इत्यस्य रचनाकारः भवति महर्षि महाकवि कालिदासः एव। कालिदासस्य विषये पुनरेकवारं न वदामि, यतोहि पूर्वं बहुवारम् एतस्मिन् विषये चर्चां कृतवान्। तर्हि मित्राणि, एते केचन अत्यन्तपरीक्षा उपयोगिनः प्रश्नाः आसन्, येषां विषये वयं चर्चां कृतवन्तः सम्यक् रूपेण। पुनः मिलामः आगामिसप्ताहे। तावत्पर्यन्तं विरमामि। जयतु भारतं, वन्दे संस्कृतं, वन्दे मातरं। धन्यवादः मित्राणि।